पुनः ततो विष्णुवृक्षं कामस्थानसमे अभि ततः विराड जायत विराजो अधिपूरुषः सजातो अत्यरित्यत्पश्चाद् भूमि मतो पुरः तस्मात् जनान्तरबहुतरिषः रामानि जगनीरे छन्दागुंसि जगनीरे तस्मात् यजुतसमागजायता तस्मागस्वा जायन्त एकेषु भयागतः गावो जगनीरे तस्मात् जाता अजावयः पादोस्य विश्वः भूतानि त्रिपादस्यामृतान् दिवि त्रिपादोऽर्धोदयपुरुषः पादोस्तेह भवत्पुनः ततो विष्णुवृक्षं कामस्थानसमे अभि ततः विराड जायत विराजो अधिपूरुषः सजातो अत्यरित्यत्पश्चाद् भूमि मतो पुरः तस्मात् जनान्तरबहुतरिषः रामानि जगनीरे छन्दागुंसि जगनीरे तस्मात् यजुतसमागजायता तस्मागस्वा जायन्त एकेषु भयागतः गावो जगनीरे तस्मात् जाता अजावयः जगमे बनेगी किपिरोह्यं पुरुषं जातामग्रतः तेन देवा अयजन्त साध्या देखायस्तये यत्पुरो ब्राह्मणस्तमसमासि बाहुराजन्यः कल्पयन् यत्पुरुषेण हविकामेव यज्ञ मतन्वता वसन्तु चासि